కష్ట కష్టాల నుంచి విముక్తికి స్థిరత్వానికి శ్రీ దుర్గా అష్టోత్తర శతనామావళి పఠనం అత్యంత శ్రేయస్కరం శ్రీ దుర్గా అష్టోత్తర

देवमात्रे नमः ॐ अनीसायै नमः ॐ विन्द्यवासिन्यै नमः ॐ महामात्रे नमः ॐ कोटिसूर्यप्रभायै नमः ॐ देवतायै नमः िस्वै नमः ॐ वर्णरु सर्वसंहारिण्यै नमः ॐ धर्मज्ञानायै नमः ॐ धर्मनिष्ठायै नमः ॐ सर्वकर्मविर्जितायै नमः ॐ कामाक्ष्यै नमः ॐ कामसंहत्यै नमः ॐ मम नमः ॐ साङ्खर्यै नमः ॐ साम्भव्यै नमः ॐ सान्तायै नमः ॐ चन्द्रसूर्याग्निलोचनायै नमः ॐ सुजाय

कृष्णपिङ्गलायै नमः ॐ ब्राह्म्यै नमः ॐ नारायणै नमः ॐ रौद्र्यै नमः ॐ चन्द्रामृतपरिश्रुताय नमः ॐ ज्येष्ठायै नमः ॐ इन्दिराय नमः ॐ महामयायै नमः ॐ जगत्सृष्ट्याधिकारिण्यै नमः ॐ ब्रह्माण्डकोटिसंस्थायै नमः ॐ कामन्यै नमः ॐ कमलालयायै नमः ॐ कात्यायन्यै ॐ कालातीताय नमः ॐ कालसंहारकारिण्यै नमः ॐ योगनिष्ठाय नमः ॐ योगिगम्याय नमः ॐ योगिध्येयाय नमः ॐ तपस्विन्यै नमः रूपायै नमः ॐ निराकाराय नमः ॐ भक्ताभीष्टफलप्रदायै नमः ॐ भूतात्मिकाय नमः ॐ नमः धानारिमध्यगताय नमः ॐ षडाधारिदिवर्धिन्यै नमः ॐ मोहितायै नमः ॐ अंशुभवायै नमः ॐ शुभ्रायै नमः ॐ सूक्ष्मायै नमः ्राय नमः ॐ निरालसायै नमः ॐ निमग्नायै नमः ॐ नीलसङ्कासाय नमः ॐ नित्यानंधिन्यै नमः ॐ हरायै नमः ॐ हराय नमः ॐ सर्वज्ञानप्रदायै नमः ॐ अनन्तायै नमः ॐ सत्यायै नमः ॐ दुर्लभरूपिण्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वगतायै नमः ॐ सर्वाभीष्टप्रदायै इति श्रीदुर्गाष्टोत्तरीर्णम् सर्वे जना सुखिनो भवन्तु शुभं भवतु